ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे तत्र सर्वादौ वयं संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इति सूत्रं पठितवन्तः। अस्य क्रियाजन्मगणनवृत्तेः संख्याशब्दार्थस्वार्थे कृत्वसुच स्यात् इति अर्थः अस्माभिः दृष्टः। तत्र पञ्चकृत्वो भुङ्क्ते इति उदाहरणं दृष्टं। ततश्च संख्यावाचकादेव अयं कृत्वसुच भवति इति कृत्वा भूरिवारान् भुङ्क्ते इत्यत्र तु अयं प्रत्ययो न भवति। भूरिकृत्वः इति वक्तुं न शक्यते। ततः द्वित्रिचतुर्भ्यः सुच इति कृत्वसुचः अपवादः अस्माभिः पठितः। द्वि त्रि चतुर् एतेभ्यः सुच इति प्रत्ययः भवति कृत्वसुजर्थे। कृत्वसुचः च अर्थः स्वार्थः, नाम संख्यावाचकः यः शब्दः तस्य यः अर्थः क्रियाभ्यः जन्मगणनार्थः स एव अर्थः तस्यापि। द्विः भुङ्क्ते, त्रिः भुङ्क्ते, चतुः भुङ्क्ते इत्यादीनि उदाहरणानि द्वित्रिचतुर्भ्यः सुच इत्यस्य सूत्रस्य अस्माभिः साधितानि। चतुर् इत्यत्र चतुर् इत्यस्मात् प्रातिपदिकात् सुचः यः स इति अवशिष्टः भवति तस्य रात्सस्य इत्यनेन लोपः अस्माभिः दृष्टः। ततः सूत्रं पठितम् एकस्य सकृच्च। एकस्य इति नाम एक इति शब्दस्य स्थाने कृत्वसुजर्थे सकृत् इति आदेशः भवति। नाम प्रत्ययस्तु सुचेव अत्रापि भवति, परन्तु सकृत् इति प्रकृतेः स्थाने आदेशः भवति। सकृत् भुङ्क्ते अर्थात् एकवारं भुङ्क्ते इति कथयामः। ततः अत्र विद्यमानस्य सकृत् सुच सकृत् स इत्यस्य संयोगान्तस्य लोपः इत्यनेन सुचः लोपः एव भवति। ततः हन्याभ्यो दीर्घात् स्युतिस्य पृक्तं हल् इत्यनेन तु लोपः न भवति इति तत्र आशङ्क्य तस्य अभयित् सीत् इत्यत्र सिच इव सुचोपि तदयोगात् इति तत्र समाधानम् उक्तम्। अर्थात् यथा सूति सि अपृक्तं हल् इत्यत्र सिच् न सम्भवति, तद्वत् तत्र सुजपि न सम्भवति। सु इत्यस्मात् स्वादिप्रत्ययः एव गृह्यते। साहचर्यवशात् एतादृशः अर्थः तत्र कल्प्यते इत्यत्र अस्माभिः विचारः कृतः। तदनन्तरं विभाषा बहोर्धः विप्रकृष्टकाले इति सूत्रं पठितम्। तत्र अविप्रकृष्टः नाम आसन्नः इत्युक्तम्।
बहुधा बहुकृत्वो वा दिवसस्य भुङ्क्ते इति तत्र बहुधा बहुकृत्वः उदाहरणद्वयम् अविप्रकृष्टत्वार्थे अस्माभिः दृष्टम्, अविप्रकृष्टकालार्थे दृष्टम्। ततः बहुकृत्वः मासस्य भुङ्क्ते इत्यत्र आसन्नकालत्वं न गम्यते इति कृत्वा प्रकृते धा प्रत्ययः न भवति, केवलः कृत्वस्सुजेव भवति। ततः तत्प्रकृतवचने मयट् इति सूत्रम् अस्माभिः पठितम्, पठ्यमानं च वर्तते। अस्य सूत्रस्य अर्थः द्रष्टव्यः वर्तते। विग्रहादिविचारस्तु अस्माभिः कृतः। वस्तुतः विग्रहः अत्र प्रकृतवचने प्राचुर्येण प्रस्तुतं प्रकृतम् इति मूले एव उक्तं खलु। प्राचुर्येण प्रस्तुतं प्रकृतं तस्य वचनं प्रतिपादनं, प्रकृतवचनं वचनम् अर्थात् प्रतिपादनम् इति तत्र उक्तं वर्तते। एवं खलु, नाम प्राचुर्यं नाम आधिक्यं, तेन युक्तं किमपि वस्तु तद्वाचकात् प्रातिपदिकात् स्वार्थे अपि च भावे स्वार्थे तत्र मयट् इति प्रत्ययः भवति। अत्र तदेव सूत्रार्थविषये एव अस्माभिः इतोपि अग्रे चर्चा अत्र कर्तव्या वर्तते, अनुवर्तनीया वर्तते। अस्य सूत्रार्थः एतावता न विचारितः वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च स्वार्थिकप्रकरणस्य अस्य 9मः पाठः प्रवृत्तः। अधुना तावत् स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे 10मः पाठः तत्र भवति आरब्धः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्प्रकृतवचने तदिति प्रथमान्तनिर्देशः प्राचुर्येणेति बहुलतया उपस्थितं प्रकृतशब्देन विवक्षितम् इत्यर्थः। नाम प्रकृतशब्देन बहुलतया यत् उपस्थितं भवति तद् उच्यते। कुतः अयमर्थः लभ्यते? उपसर्गबलादिति भावः इत्युक्तम्। इतः अग्रे अधुना पठामः। तर्हि 10मस्य पाठस्य आरम्भे एतस्य सूत्रस्य च अर्थविवरणपूर्वकं वयम् अग्रे गच्छन्तः स्मः। व्याख्याता कथयति प्रतिपादनमिति बोधनम् इत्यर्थः। एवं खलु, पश्यन्तु, प्राचुर्येण प्रस्तुतम् अर्थात् प्रकृतं, प्रकृतस्य वचनम् अर्थात् प्रतिपादनम् अर्थात् बोधनम्। एवं रीत्या तत्र वचनशब्दात् अयमर्थः आगतः। भावः इति मूले उक्तं खलु। भावे अधिकरणे वा ल्युट् इति क्व वचनम् इत्यत्र। ल्युट् सूत्रे वचनम् इत्यत्र दृश्यते, वच परिभाषणे इत्यस्मात् धातोः ल्युट् यः वर्तते सः भावार्थे अथवा अधिकरणे भवितुम् अर्हति। कथयति तथा च प्रकृतस्य बोधने सति इत्यर्थः। एवं किल, कथयति
प्राचुर्यविशेषण नाम इदानीं तत्र सूत्रार्थः वस्तुतः कः फलति इति कथयति। प्राचुर्यविशेषणकवस्तुवृत्तेः नाम यः शब्दः प्राचुर्यविशेषणवस्तुवृत्तिः वर्तते, नाम यं शब्दमादाय तत्र कस्यचित् वस्तुनः प्राचुर्यम् उच्यमानं वर्तते, एवं किल। ततः तदेव प्राचुर्यं नाम तदेव आधिक्यं कथयति। वृत्तेः प्रथमान्तात् तत् कीदृशं स्यात्, प्रथमान्तं स्यात्। कुतः तत् प्रकृतवचने मयट् इत्यत्र प्रथमम् एव पदं तत् इति यद् वर्तते तत् प्रथमान्तं भवति। स्वार्थे मयट् इति फलति, नाम तादृशार्थोपेतात् तत्र स्वार्थे मयट् इति प्रत्ययः सम्भवति अथवा भवति इति भावः। अग्रे कथयति, अत्र प्राचुर्यविशिष्टं वस्तु प्रकृतेः अर्थः। नाम प्राचुर्यसहितं यद् वस्तु वर्तते तत् प्रकृतेः अर्थः भवति, तस्मिन् अर्थे एव अयं मयट् भवति। प्रत्ययस्तु तद्योतकः, प्रत्ययः केवलः तस्य द्योतकः भवति, एवं किल। तर्हि किमुक्तं, भावे अधिकरणे च। भावे इत्यत्र तु उक्तं, नाम भावः इति यदि अर्थः स्वीक्रियते, नाम वचनम् इत्यत्र भावे ल्युट् वर्तते इति अर्थं स्वीकुर्मः, तर्हि तस्य प्रकृतस्य बोधने सति इति अर्थः लभ्यते। अधिकरणार्थे यदि ल्युटं स्वीकुर्मः तर्हि कः अर्थः गम्यते तदपि अस्माभिः स्फुटीकर्तव्यम्। अर्थद्वयमादाय अत्र निष्पन्नानाम् उदाहरणानाम् अस्माभिः अर्थः अवगन्तुं शक्यः। विविधः अर्थः अस्मात् ल्युडन्तवचनशब्दात् आयाति। अग्रे कथयति, अधिकरणे वेति। मूले उक्तं खलु अधिकरणे वेति। कथयति, तथा च प्राचुर्यविशेषणकं यद्वस्तु यस्मिन्नुच्यते तदधिकरणे वाच्ये तादृशवस्तुवृत्तेः शब्दात् मयडिति फलितम्। एवं खलु। प्राचुर्यविशेषणकं वस्तु नाम यद्वस्तु प्राचुर्येण वर्तते तद्वस्तु यस्मिन्नुच्यते। यस्मिन् नाम कश्चन आधारः, तदधिकरणे नाम तस्मिन् अधिकरणे तस्मिन् आधारे वाच्ये तादृशवस्तुवृत्तेः, तद् यद्वस्तु वर्तते तादृशवस्तुवृत्तिः यः शब्दः वर्तते, नाम तादृशवस्तुवाचकः यः शब्दः वर्तते तस्मात् शब्दात् मयट् इति प्रत्ययः भवति इति फलितम् इति अर्थः लब्धः भवति इति अर्थः। कथयति, अत्र पक्षे नाम अधिकरणत्वपक्षे प्राचुर्यविशिष्टम् उच्यमानं वस्तु प्रकृत्यर्थः। प्राचुर्यविशिष्टं यद् उच्यमानं वस्तु भवति तत् प्रकृतेः अर्थः भवति, तदधिकरणं प्रत्ययार्थः। नाम तस्य अपि वस्तुनः अधिकरणं यद् भवति तद् प्रत्ययस्य अर्थः भवति। पूर्वं नाम भाववचनम् इत्यत्र भावल्युटं स्वीकृत्य कः अर्थः आगतः, तत्र उक्तम् अत्र प्राचुर्यविशिष्टं वस्तु प्रकृतेः अर्थः भवति। सम्यक्। प्रत्ययस्तु तद्योतकः भवति। अत्र कः भेदः अस्ति नाम अत्र प्राचुर्यविशिष्टम् उच्यमानं वस्तु यद् भवति तद् प्रकृत्यर्थः भवति, तदधिकरणं प्रत्ययस्य अर्थः भवति। तदिदम् उदाहरणानां सिद्धिवेलायाम् इतोपि स्फुटं भविष्यति, परन्तु एवं रीत्या द्विविधाः अर्थः अत्र सम्भवति इति अस्माभिः तत्र बुद्धौ स्थापनीयम्। एवं खलु। अग्रे उच्यते,
तंत्रेण अर्थद्वये सूत्रतात्पर्यं व्याख्यानात्। तंत्रेण नाम विशिष्टया व्यवस्थया तत्र लक्ष्यं दृष्ट्वा एतादृशं विशिष्टं तन्त्रम् आश्रित्य नाम उपायविशेषम् आश्रित्य सूत्रस्य अर्थद्वयम् अत्र उपलब्धं भवति। तादृश अर्थद्वये इदं सूत्रं कार्यं करोति। कुतः? व्याख्यानात्। व्याख्यानं कुतः? लक्ष्यं दृष्ट्वा, लक्ष्यानुसारम्। अग्रे कथयति, यद्यपि आद्यपक्षे प्रथमः पक्षः नाम भावार्थमादाय यः अर्थः अत्र उक्तः, यद्यपि आद्यपक्षे स्वार्थिकप्रकरणपाठः समञ्जसः न तु द्वितीयपक्षे। एवं खलु? नाम स्वार्थिकप्रकरणं पठन्तः स्मः, आद्यपक्षे अस्माभिः किम् उक्तं तत्र? अत्र प्राचुर्यविशिष्टं वस्तु प्रकृतेः अर्थः भवति, प्रत्ययस्तु तस्याः प्रकृतेः एव द्योतकः भवति इति खलु उक्तम्। अत्र तु तथा नास्ति। अत्र तु नाम द्वितीयपक्षे अधिकरणल्युडन्तं यदि गृह्णीमः तर्हि तत्र उच्यते प्राचुर्यविशिष्टम् उच्यमानं वस्तु प्रकृतेः अर्थः भवति, तदधिकरणं प्रत्ययस्य अर्थः भवति। तर्हि प्रत्ययः यः अस्ति सः स्वार्थिकः वर्तते इति वक्तुं न शक्यते खलु। सः तु अधिकरणार्थे प्रवृत्तः इति कथयति। नाम स्वार्थिकप्रकरणपाठः नाम आद्यपक्षे स्वार्थिकप्रकरणम् इदं तत्र स्वार्थे एव अयं प्रत्ययः मयट् विहितः वर्तते इति सामञ्जस्यं भवति प्रथमे अर्थे भावार्थे। द्वितीये अर्थे तु प्रत्ययः स्वार्थं विहाय नाम प्रकृतेः यः अर्थः अस्ति तमर्थं विहाय अधिकरणार्थं द्योतयति इत्युक्तं खलु, इति प्रतिपादितं खलु। तथापि कथयति, तथापि अथ स्वार्थिकाः इति मूलं प्रायिकाभिप्रायम् इति न दोषः। एवं खलु? नाम तत्र पूर्वं प्रकरणारम्भे मूले एव उक्तं खलु, अथ स्वार्थिकाः निरूप्यन्ते, अथवा एते अस्मिन् प्रकरणे स्वार्थिकाः प्रत्ययाः वर्तन्ते। तत्तु प्रायिकं नाम प्रायशः बाहुल्येन भवति, परन्तु सर्वथा भवति इति नास्ति। क्वचित् स्वार्थेतरार्थे अपि अत्रत्याः प्रत्ययाः विहिताः स्युः इति भावः। सम्यक्। ततः मूले उच्यते आद्ये, व्याख्याता तत्र इङ्गितं करोति आद्ये इति कथयति, भावल्युट्पक्षे इत्यर्थः। नाम भावल्युडन्तात् यः अर्थः अस्माभिः स्वीकृतः। किमुच्यते? प्रकृतम् अन्नम् अन्नमयम्। कोऽर्थः? प्रचुरम् अन्नम् इत्यर्थः। कथयति स्वार्थिकत्वात् प्रकृतिलिङ्गता। स्वार्थे प्रत्ययः विहितः, अतः स्वार्थिकस्य प्रकृतिवत् अत्र लिङ्गं वचनं च भवति, लिङ्गं भवति। अतः अन्नमयम्। तर्हि प्रथमान्तात् अत्र मयटि सति अयमर्थः उपलब्धः। आधिक्येन विद्यमानम् अन्नम् अन्नमयम् इति भावः। समीचीनं। ततः अपूपमयः कथयति प्रचुरः अपूपः इत्यर्थः। एवं खलु? आधिक्येन विद्यमानः अपूपः, अपूपमयः प्रथमान्तात् मयटि सति इदं सिद्ध्यति। अग्रे यवागुमयी, प्रचुरा यवागुः इत्यर्थः। टित्वात् ङीविति भावः। यवागू शब्दः ऊकारान्तः स्त्रीलिङ्गे भवति इति वयं जानीमः। अतः यवागूः इति तत्र सिद्धं भवति इति प्रथमार्थे नाम भावार्थे अत्र उदाहृतम्।
इदानीं द्वितीयः कः अधिकरणार्थः तत्र व्याख्याता इङ्गितं करोति द्वितीय इति। द्वितीये अन्नमयो यज्ञः कथयति अधिकरणल्युट्पक्षे इत्यर्थः। अधिकरणल्युटः पक्षे इदं द्वितीयं रूपं सिद्ध्यति इति। कः किं किम् उदाहरणम्? अन्नमयो यज्ञः एवं खलु। नाम अन्नस्य आधिक्यं भवति यस्मिन् तादृशः यज्ञः इत्यर्थः। तर्हि पश्यन्तु, यज्ञः अत्र अधिकरणरूपः तस्य बोधो भवति। प्राचुर्येण प्रस्तुतम् अन्नं यस्मिन् एवं रीत्या विग्रहः अत्र ज्ञेयः। व्याख्याता कथयति पश्यामः। इष्टिषु दशौदनाः पशौ तं सोमसहस्रम् इत्यादि वाक्यैः उच्यमानानि प्राचुर्यविशिष्टान्नानि इत्यर्थः। इष्टिषु दशौदनाः इति यज्ञसन्दर्भे प्रयुज्यमानं किञ्चन वैदिकं विधानं। तत्र दशौदनाः इति नाम आधिक्येन तत्र ओदनाः भवन्ति अथवा ओदनः भवति। कथयति इत्यादि वाक्यैः उच्यमानानि प्राचुर्यविशिष्टान्नानि इत्यर्थः। नाम प्राचुर्यविशिष्टान्नानि अत्र अर्थः गम्यते अत्र वैदिकवचनस्य। अग्रे कथयति अस्वार्थिकत्वेन प्रकृतिलिङ्गत्वाभावात् विशेष्यनिघ्नता इति। तदेव प्राचुर्येण प्रस्तुतम् अन्नं यस्मिन् एवमत्र विग्रहः भविष्यति अधिकरणपरतया। तर्हि यस्मिन् नाम कस्मिन्? तद् अधिकरणं किं? सः यज्ञः वर्तते। अतः अत्र यज्ञरूपः यः विशेष्यः वर्तते तस्य लिङ्गं गृहीष्यति इदं तद्धितान्तं पदम्। यतः प्रकृते स्वार्थिकत्वं नास्ति प्रत्ययस्य। प्रकृते तु अधिकरणबोधः वर्तते। अधिकरणत्वेन च अत्र यज्ञः उपतिष्ठते। अग्रे अपूपमयं पर्वेति एवं किल। पर्वणि प्रचुराः अपूपाः कार्याः इत्याद्युच्यमानापूपाधिकरणं पर्व इत्यर्थः। नाम अस्मिन् पर्वणि आधिक्येन अपूपाः कर्तव्याः वर्तन्ते। अतः इदं पर्व तत्र अपूपमयं पर्व भवति। अतः अत्र तदेव नाम प्राचुर्येण प्रस्तुताः अपूपाः यस्मिन् पर्वणि तत्पर्व अपूपमयं भवति इति तत्र विग्रहम् अपि ज्ञातव्यम्। यतः तत् प्रकृतवचनं नाम प्राचुर्येण प्रस्तुतं प्रकृतं तस्य वचनं प्रतिपादनं नाम बोधनं तस्य कथनम् एवं किल। अग्रे कथयति अस्वार्थिकत्वात् विशेष्यनिघ्नता। अत्रापि प्रत्ययः स्वार्थं न बोधयति, अधिकरणार्थं बोधयति। तत्र वचनशब्दे अधिकरणल्युडन्तत्वपक्षे कथयति केचित्तु द्वितीयपक्षे वचनशब्दः अधिकरणल्युडन्तः प्रकृत्यर्थः न विवक्षितः इत्याहुः। एवं खलु। केचित्तु द्वितीयपक्षे नाम अधिकरणत्वं यदा स्वीक्रियते वचनशब्दः अधिकरणल्युडन्तः अस्तु प्रकृत्यर्थः न विवक्षितः नाम प्रकृत्यर्थस्तु न विवक्षितः इत्येव कथयन्ति। तथा सति प्राचुर्यविशिष्टान्नाधिकरणं यज्ञः इत्येव बोधः न तु उच्यमानत्वस्य बोधः। नाम उच्यमानत्वस्य बोधः अत्र न भवति, केवलस्य अधिकरणस्य एव बोधः भवति इति केचन कथयन्ति। परन्तु प्रकृते तु उच्यमानः यः पदार्थः वर्तते तस्यापि
प्राचुर्यं यस्य वर्तते तस्यापि बोधः भविष्यति प्रकृत्या प्रत्ययेन केवलेन अधिकरणार्थस्य बोधः भविष्यति इति केषाञ्चन मतं पुरस्कृत्य अत्र उच्यमानं वर्तते इदं विवरणम्। एतावान् विषयः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते समूहवच्च बहुषु इति। तत्र समूहवत् इति प्रथमं पदं भवति, अव्ययपदं भवति। वति प्रत्ययान्तम् इदम् अव्ययं भवति। वति प्रत्ययस्य च विषये अस्माभिः अत्र तद्धितेष्वेव सुष्ठु पठितम्। बहुषु इति तत्र बहुशब्दस्य बहुवचनान्तं भवति, प्रथमाविभक्तेः बहुवचने भवति, नैव सप्तम्याः विभक्तेः बहुवचने भवति। व्याख्याता कथयति तत्प्रकृतवचने इत्येव, नाम तत्प्रकृतवचने मयट् इत्यस्मात् तत्प्रकृतवचने इत्यस्य अनुवर्तनं भवति, मयटः अपि अनुवर्तनं भवति। समीचीनम्। अपि च तत्प्रकृतवचने इत्यस्मात् नाम इति पदम् अनुवर्तते इति कृत्वा तत्र वचनसन्दर्भे यथा अस्माभिः भावल्युडन्तत्वम् अधिकरणल्युडन्तत्वम् आदाय द्विविधः अर्थः दृष्टः, तादृशः अर्थः अत्रापि भवति। एवं किल? आम्, मयट् अत्र अनुवर्तते वा न वा इति पश्यामः, अग्रे चिन्तनीयमस्ति। अत्र तत्र व्याख्याता इंगितं करोति सामूहिका इति। मूले पश्यन्तु, सामूहिकाः प्रत्ययाः अतिदिश्यन्ते जान् मयट्, एवं मयडपि आनीयते अत्र। सामूहिकाः, कुतः सामूहिकाः, के ते सामूहिकाः प्रत्ययाः भवन्ति इति चेत् अस्माभिः पठिताः वर्तन्ते ते। कथयति तस्य समूहः इत्यधिकारविहिताः प्रत्ययाः इत्यर्थः। अस्माभिः चतुर्थाध्यायस्य द्वितीयपादस्य तस्य समूहः इति 36 सूत्रादारभ्य तत्रैव 50 सूत्रं यावत् इनित्रिकट्यचश्च तत्र याभ्यः प्रकृतिभ्यः यः प्रत्ययः पठितः सः प्रत्ययः तस्य समूहः इत्यस्मिन् अर्थे पठितः। समीचीनं। ते अत्रापि भवन्ति। सूत्रार्थं कथयति बहुषु प्राचुर्यविशिष्टेषु वर्तमानात् शब्दात् स्वार्थे समूहवत् प्रत्ययाः स्युः इत्यर्थः। एवं खलु? बहुषु प्राचुर्यविशिष्टेषु अर्थेषु यः शब्दः विद्यमानः भवति तादृशात् स्वार्थे समूहवत् प्रत्ययाः भवन्ति। कथयति यद्वा बहुत्वविशिष्टानि प्राचुर्यविशिष्टानि वस्तूनि, बहुत्वविशिष्टानि अर्थात् प्राचुर्यविशिष्टानि वस्तूनि यस्मिन् अधिकरणे उच्यन्ते तदधिकरणे वाच्ये तद्वस्तुवृत्तेः शब्दात् समूहवत् प्रत्ययाः स्युः इत्यर्थः। नाम तदेव, यथा वचनशब्दस्य अर्थद्वयम् आदाय अस्माभिः पूर्वम् उदाहरणानि दृष्टानि साधितानि, तद् अर्थद्वयस्य अत्रापि अनुवर्तनम् अस्ति। अर्थात् वचनशब्दः अत्रापि तत्र अनुवृत्तिं भजते एव इति कृत्वा सः तदर्थद्वयम् अत्रापि भविष्यत्येव। सम्यक्। तत्र कथयति आद्ये उदाहरति, नाम यत्र स्वार्थे एव एते सामूहिकाः प्रत्ययाः भविष्यन्ति प्रकृत अर्थे, तत्र प्रथमे अर्थे
न प्रकृतेः अर्थे एव यदा एते भविष्यन्ति तदा तत्र किम् उदाहरणं सम्भवति, तत्र उदाहरति किम्? मोदकाः प्रकृताः मौदकिकम् इति मूले उक्तं खलु। मोदकाः प्रकृताः मौदकिकम् इत्युच्यते किल। यत्र मोदकानां प्राचुर्यं वा बाहुल्यं वा भवति तत् मौदकिकम् इत्युच्यते। कथयति अचित्तहस्तिधेनोष्ठक् इति सामूहिकष्ठक्। समूहवत् तत्रापि प्रत्ययः जातः। इदं च ठक् विधायकं सूत्रं तस्य समूहः इत्यस्मिन् अधिकारे वर्तते। अतः समूहवच्च बहुषु इति सूत्रसहकारेण तस्य सूत्रस्य अत्रापि प्रवृत्तिः भवति। एतादृशी व्यवस्था च न अस्माकं नवीना, तद्धितेषु इतः पूर्वमपि द्वित्रेषु स्थलेषु अस्माभिः एतादृशी व्यवस्था दृष्टा वर्तते। कथयति स्वार्थिकत्वेपि प्रकृतिलिङ्गतातिक्रमः कुटीरवत् इति। क्वचित् प्रकृतेः लिङ्गत्वं नापि भवति इति पक्षद्वयम् अस्माभिः पूर्वं पठितमेव खलु। अतः स्वार्थिकत्वम् अस्ति चेदपि प्रकृतिलिङ्गतातिक्रमः नाम प्रकृतेः लिङ्गं यद् वर्तते तस्य अतिक्रमणं कृत्वा प्रकृते नपुंसकत्वं प्रवर्तते। अतः मोदकाः प्रकृताः मौदकिकं। तर्हि मोदकशब्दात् ठकि सति ठस्य इकादेशः आदिवृद्धिः अलोपः मौदक इक मौदकिक ततः सुप्रत्ययः अमादेशः मौदकिकम् इति सिद्ध्यति। मयटि मोदकमयं नाम चान्मयट् इत्यपि उक्तं खलु। अतः पक्षे मोदकमयम् इत्यपि भविष्यति। समीचीनं। शाष्कुलिकं शष्कुलीमयम् इति उदाहरणद्वयं। कोऽर्थः कथं विग्रहः? शष्कुल्यः प्रचुराः इत्यर्थः। आधिक्येन विद्यमानः शष्कुल्यः। अत्रापि कथयति पूर्वट्ठक् अर्थात् अचित्तहस्तिधेनोष्ठक् समूहवच्च बहुषु इति सूत्रसहकारेण अचित्तहस्तिधेनोष्ठक् इति सूत्रद्वारा तत्र ठक् प्रत्ययः लब्धो भवति। अतः शष्कुली ठक् इकादेशः आदिवृद्धिः इलोपः शाष्कुलिक सुप्रत्ययः शाष्कुलिकम्। अत्रापि कथयति प्रकृतिलिङ्गादिक्रमश्च प्रकृतिलिङ्गमाश्रित्य न प्रवर्तते इदम्, अतः शाष्कुलिकम् इति सिद्ध्यति। एवं खलु। ततः द्वितीये अर्थे मूले कथयति द्वितीये अर्थे नाम यत्र प्रत्ययद्वारा अधिकरणबोधः भवति तत्र प्रकृतवचने इत्यत्र वचनशब्दस्य भावल्युडन्तग्रहणात् कथयति द्वितीये अर्थे मौदकिको यज्ञः इति। मोदकाः अस्मिन् यज्ञे उच्यन्ते इति विग्रहः। एवं खलु। तर्हि तादृशः अयं यज्ञः मौदकिकः इति भवति। पक्षे मयट् अपि भवति। अतः मोदकमयः इत्यपि तत्र उदाहरणं सम्भवत्येव इति एतावान् विषयः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते अनन्तावसथेतिह भेषजान्यः। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र प्रथमं पदं भवति अनन्तावसथेतिह भेषजातु इति। पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। ञः
इति द्वितीयं पदं भवति, प्रथमान्तं विधीयमानं। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अनुवर्तन्ते। अत्र विग्रहः प्रथमस्य पदस्य कार्यः, अनन्तश्च आवसथश्च इतिहश्च भेषजञ्च। अनन्तावसथेतिह भेषजं, तस्मात् अनन्तावसथेतिह भेषजात् समाहारद्वन्द्वः अत्र भवति। ततः तत्र व्याख्याता सूत्रार्थं कथयति। अनन्त आवसथ इतिह भेषज एभ्यः स्वार्थे ञप्रत्ययः स्यात् इत्यर्थः। एभ्यः स्वार्थे अत्र ञप्रत्ययो भवति। अग्रे उच्यते उदाहरणानि। अनन्त एवेति, मूले पश्यन्तु, अनन्त एव आनन्त्यं। कथयति अन्तो नाशः, तस्य अभावः अनन्तः। अर्थाभावे नैतत्पुरुषः वर्तते। क्व अनन्तः इत्यत्र कथयति अर्थाभावे अव्ययीभावेन तद्विकल्पस्य उक्तत्वात्। नाम अर्थाभावार्थे तदस्माभिः नै इत्यत्र पठितम्, अतः अव्ययीभावः तत्र विकल्प्यते। अतः एषा पङ्क्तिः नैतत्पुरुषसमासे, नाम अयं सिद्धान्तः नैतत्पुरुषसमासे अस्माभिः पठितः। आम्, तर्हि अनन्तः एव आनन्त्यम्। अग्रे आवसथ एव आवसथ्यं, मूले पश्यन्तु। आवसथ एव आवसथ्यम्। आवसथः नाम आहवनीयः यः अग्निः भवति, तस्य कृते कल्पितः स्थानविशेषः। किं कथयति कोशकारः, पश्यामः। आवसन्त्यत्र गृहम् इत्यपि अर्थः वर्तते। किञ्च क्लीबे नपुंसकलिङ्गे अपि अयं शब्दः श्रूयते। गृहं, विश्रामस्थानम्, अग्निगृहम्, अग्निहोत्रस्थानं। सत्यम्, अग्निहोत्रस्थानं, अग्निहोत्रं यत्र क्रियते तत् स्थानमपि आवसथशब्दवाच्यं भवति। सम्यक्। अतः आवसथ एव आवसथ्यम् इत्युच्यते। तृतीयः शब्दः वर्तते सूत्रे इतिह इति। व्याख्याता कथयति इतिह इति निपातसमुदायः। व्याख्याता कथयति स च निपातसमुदाय इति कथयति स च उपदेशपारम्पर्ये वर्तते। उपदेशस्य पारम्पर्यम् अर्थात् इतिहासः। उपदेशस्य पारम्पर्यार्थे अयं निपातसमुदायः, नाम निपातद्वयम् अत्र वर्तते, अव्ययद्वयम् अत्र वर्तते। इति एकं, ह इति च अपरम्। तस्मात् स्वार्थे ञः, सर्वत्र ञः प्रत्ययः। गतोदाहरणद्वये अपि ञः इति प्रत्ययः कृतः, प्रकृते अपि। ञः इत्यस्य ङित्करणे तु आदिवृद्धिः प्रयोजनं भवति, एवं खलु। तस्मात् स्वार्थे ञः, अतः स्वार्थे अत्र ञ इति प्रत्ययो भवति इति भावः। ततः पारम्पर्योपदेशे स्यात् ऐतिह्यम् इतिहाव्ययम् इत्यमरः। ऐतिह्यम् इति पारम्पर्योपदेशार्थे भवति इति। परम्परायाः उपदेशः। एवं परतः परम् इत्थम् अस्माकं प्रवृत्तम् ऐतिह्यम् इत्युच्यते। इतिह इति शब्दात् ञप्रत्यये सति ऐतिह्य इति रूपं सिद्धं भवति। तत्र च तस्य अर्थः इतिहासः इति अवगन्तुं शक्यते सरलभाषया।
यद्यपि अत्र अत्रत्य विवरणं विद्यमानमपि सरलतममेव वर्तते। अस्तु, अग्रे उच्यते भैषज्यम्। भेषजम् औषधं, यतः अग्रिमशब्दः भेषजशब्दः वर्तते सूत्रे। भेषजम् औषधं तदेव भैषज्यम्। भेषजौषधभैषज्यानि इत्यमरः इत्युच्यते। तर्हि ञप्रत्यये सति अयमपि शब्दः तत्र सिद्धो भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते देवतान्तादर्थ्ये यत् इति। सूत्रे त्रीणि पदानि वर्तन्ते। देवतान्तात् इति एकं पदं पञ्चम्यन्तं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं वर्तते। तादर्थ्ये इति सप्तम्यन्तं वर्तते, सप्तमी विभक्तेः एकवचनान्तं। यत् इति च प्रथमान्तं पदं भवति। देवता अन्ते यस्य सः देवतान्तः, तस्मात् देवतान्तात्। तदर्थः एव तादर्थ्यं, तस्मिन् तादर्थ्ये। एवं रीत्या अनयोः द्वयोः पदयोः विग्रहः ज्ञेयः। तस्य अर्थः तदर्थः, तदर्थः एव तादर्थ्यम्। किं कथयति व्याख्याता, ततः पूर्वं किं किञ्च अत्र अनुवर्तते इत्यपि खलु द्रष्टव्यं। प्रकृते तदेव तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषाम् अधिकारो वर्तते। उच्यते तच्छब्देन देवतान्तस्य अर्थः उच्यते। तादर्थ्ये इत्यत्र यः तच्छब्दः प्रयुक्तः खलु, तस्य अर्थः तदर्थः, तदर्थ एव तादर्थ्यं। तत्र तच्छब्देन देवतान्तस्य अर्थः उच्यते। नाम देवतान्तं यत् शब्दस्वरूपं तस्य यः अर्थः, सः अर्थः तच्छब्देन अत्र कथ्यते। तस्मै अयं तदर्थः। तत् तादर्थ्यमित्यस्य अर्थं कथयन्नस्ति। तस्मै अयं तदर्थः। ततः स्वार्थे चतुर्वर्णादित्वात् श्यङ् इत्यर्थः। नाम तदर्थ एव तादर्थ्यम् इति भावः। तदुक्तमपि विग्रहवेलायाम् अस्माभिः। अधुना सूत्रार्थं बोधयति, कथयति देवतान्तात् प्रातिपदिकात् यत् स्यात् प्रकृत्यर्थार्थे, प्रकृत्यर्थार्थे वस्तुनि वाच्ये इत्यर्थः। एवं खलु देवतान्तः यः शब्दः अथवा देवतान्तं यत् प्रातिपदिकं, तस्मात् तादर्थ्ये वाच्ये गम्यमाने यत् प्रत्ययः स्यात्। अत्र उक्तं किमुक्तं, यत् प्रत्ययः स्यात् प्रकृत्यर्थार्थे वस्तुनि वाच्ये। प्रकृतेः यः अर्थः वर्तते तदर्थं यद्वस्तु वर्तते तादृशवस्तुनि वाच्ये अयं प्रत्ययः वर्तते इति भावः। समीचीनम्। अग्रे उदाहरणं प्रस्तौष्यते। ततः पूर्वं कथयति व्याख्याता त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता। नाम त्यज्यमानं यद्द्रव्यं, नाम यद्दीयमानं समर्प्यमाणं वर्तते अग्न्यादौ उद्देश्यविशेषः देवता। नाम यः देवता तस्य, या देवता तस्य ग्राहिका भवति, तादृश उद्देश्यविशेषः देवता इत्युच्यते। कथयति उद्देश्यविशेषे देवता मन्त्रस्तुत्या च इत्युक्तं सास्य देवता इत्यत्र। नाम मन्त्रस्तुत्या, नाम मन्त्रेण स्तुतिः क्रियते यस्य, सा अपि देवता इति भवति इति सास्य देवता इत्यत्र उक्तं। कथयति अतः पितृदेवत्यं रक्षोदेवत्यम् इत्यादौ न अव्याप्तिः। पितृदेवत्यं रक्षोदेवत्यम् इत्यादिषु अव्याप्तिर्न भवति। नाम इत्यादिषु अपि तत्र
देवतात्वं भवत्येव पितॄदीनाम् इति कृत्वा तत्रापि देवतार्थम् आदाय क्वचित् यः प्रत्ययः उक्तः वर्तते तस्य प्रवृत्तिः भवत्येव। यतः देवशब्दस्य अर्थः एकः एव इति नास्ति, बहवः अर्थाः भवन्ति। दीव्यति यः सोऽपि देवता, क्रीडति यः सोऽपि देवता, विजिगीषा यस्य वर्तते सः अपि देवः भवितुम् अर्हति। कथयति पितृदेवत्यमिति उदाहृतं वर्तते, उदाहरणं दत्तं वर्तते। ततः पूर्वम् अग्निदेवतायै इदम् अग्निदेवत्यम् इति वर्तते। ततः पूर्वम् उदाहृतम्। अग्निदेवता या वर्तते तस्यै इदं यद् हविः वर्तते तद् हविः अग्निदेवत्यम् इत्युच्यते। अग्निदेवता शब्दः अत्र आदौ एव साध्यते। अग्निः देवता यस्य हविषः, नैव अग्निः अग्निश्च एषा देवता च अग्निदेवता, एवं कर्मधारयः अपि कर्तुं शक्यते। कर्मधारय एव कर्तव्यः। तदनन्तरम् अग्निदेवतायै इदम् इत्यस्मिन् अर्थे तत्र अग्निः स्यात् नाम पुंसि, परन्तु देवताशब्दस्तु स्त्रियामेव भवति। तलन्तं स्त्रियाम् इति अस्माभिः पठितं। पुमानपि एतेन स्त्रीलिङ्गे विद्यमानेन शब्देन वक्तुं शक्यः, क्लेशो नास्ति। कुतः? तलन्तस्य नित्यस्त्रीलिङ्गत्वात्। ततः अग्निदेवता इति चतुर्थ्यन्तात् देवतान्तात् तादर्थ्ययति तेन यत् प्रत्ययः भवति अग्निदेवताया, यस्य चैतन्येन आलोपः भवति। अग्निदेवत् या अग्निदेवत्या, ततः सु अम् इत्यादिकं विधाय अग्निदेवत्यम् इति रूपं च तत्र सिद्धं भवति। समीचीनम्। पितृदेवत्यम् इति उदाहरणं यद् वर्तते तद्विषये व्याख्याता कथयन्नस्ति। किं कथयति? देवताशब्दस्य देवाः, मनुष्याः, पितरः, असुराः, रक्षांसि, पिशाचाः इत्यादि जातिविशेषपरत्वे तु अत्र अव्याप्तिः स्यात् इति भावः। अत्र नाम क्व अव्याप्तिः स्यात्? नाम पश्यन्तु, आदौ तु देवताशब्दस्य बहवः अर्थाः उक्ताः। के? देवाः, मनुष्याः, पितरः, असुराः, रक्षांसि, पिशाचाः इत्यादि श्रुतिपुराणादि प्रसिद्धजातिविशेषपरत्वे तु प्रसिद्धजातिविशेषवाचकः यदा देवशब्दः यत्र उच्यते तदा तु अत्र अव्याप्तिः स्यात्। पितृदेवत्यम् इत्यत्र यत् प्रत्ययः एषः न स्यात्। नाम प्रसिद्धजातिविशेषपरत्वे तत्र देवताशब्दः प्रयुक्तः दृश्यते। ताः जातयः परिगणिताः: देवाः, मनुष्याः, पितरः, असुरः, रक्षांसि अर्थात् राक्षसाः। एवं खलु? तर्हि नाम अव्याप्तिवारणं कुतः? विधानसामर्थ्यात् वा देवतान्तादर्थ्ये यत्। ततः पूर्वमस्ति सम्बन्धः, तदेव कथयति। पूर्वं पश्यन्तु, देवतान्तात् प्रातिपदिकार्थात् यत् स्यात् प्रकृत्यार्थे वस्तुनि वाच्ये इत्यर्थः। प्रकृत्यार्थं यद्वस्तु वर्तते तद्वस्तु वाच्ये। त्यज्यमानद्रव्ये उद्देश्य विशेषः देवता, मन्त्रस्तुत्या च इत्युक्तं सास्य देवता इत्यत्र। एवं रीत्या सास्य देवता इत्यत्र उक्तरीत्या देवताशब्दस्य अर्थः यदि गृह्येत, त्यज्यमानद्रव्ये उद्देश्यविशेषः अपि देवता भवति। तर्हि पितृदेवत्यम् इत्यादिषु अपि तत्र रूपं सिद्ध्यति। रक्षोदेवत्यम् इत्यादिषु अपि यत् प्रत्ययः सम्भवति। परन्तु श्रुतिपुराणादिषु यथा उक्तं, नाम देवता शब्दः यः भवति सः देवाः, मनुष्याः, पितरः, असुराः इत्यादि श्रुतिपुराणप्रसिद्धजातिविशेषत्वमेव यदि स्वीक्रियेत तर्हि तु अव्याप्तिः भवेत्। नाम यत् प्रत्ययः एषः न स्यात् इति। अतः यदि तु
सास्यदेवता इत्यत्र उक्तलक्षणरीत्या देवतार्थं गृह्णीयाम तदा तु अत्र यत् प्रत्ययः सम्भवत्येव अव्याप्तिः न भवति इति भावः। अग्रे कथयति भाष्ये तु पितृदेवत्यम् इति न सिद्ध्यति इति आक्षिप्य, नाम पितृदेवत्यम् इति प्रयोगः एव न सिद्ध्यति इति आक्षिप्य दिवेः ऐश्वर्यकर्मणो देवः, दिवु इति धातुः यः वर्तते तत्र ऐश्वर्यकर्मणः देवः एवं खलु। दिवेः कर्म ऐश्वर्यं, तस्य ऐश्वर्यकर्मणः देवः भवति इति उच्यते। कथयति तस्मात् स्वार्थे तल् इति समाहितम्। नाम तत्र देवताशब्दः इत्थं व्याख्यातः। कथयति हविः प्रति पित्रादीनाम् ईश्वरत्वं स्वामित्वं। हविस्तु यजमानस्य स्वं, तच्च यजमानेन अज्ञाद्युद्देश्येन त्यक्तं चेत् अज्ञादिस्वामिकं भवितुमर्हति। अतो देवतात्वं त्यज्यमानद्रव्योद्देश्यत्वविशेषात्मकमेव भाष्यरीत्यापि पर्यवस्यति इत्यलम्। नाम तदेव भाष्ये पितृदेवत्यम् इति रूपं न सिद्ध्यति इति आक्षिप्तं वर्तते। तत्र प्रकारान्तरेण देवताशब्दः उक्तः वर्तते। ऐश्वर्यकर्मणः देवः, परन्तु ऐश्वर्यकर्मणः देवः इति यत् कथयन्नस्ति तत्र षष्ठी आश्रीयते यदि ऐश्वर्यकर्मणः देवः अथवा पञ्चमी आश्रीयते एव, नाम ऐश्वर्यकर्म यद्भवति तस्मात् देवः इति भवति इति। अथवा षष्ठी आश्रिता चेत् तर्हि तु सम्बन्धः भवेत्। ऐश्वर्यकर्मणा सम्बन्धः यस्य सः देवः। विस्तराय तु अत्र भाष्यमेव द्रष्टव्यम्। अग्रे किमुक्तं तस्मात् स्वार्थे तल् इति समाहितम्। अस्तु हविः प्रति पित्रादीनाम् ईश्वरत्वं स्वामित्वम् इति भवति। एवं खलु। अपि च पितृशब्दस्यापि बहवः अर्थाः सन्ति इत्यत्रापि अवधानं कुर्वन्तु। अस्माकं जन्म प्रदत्तं यैः ते एव पितरः इति न। दिग्विशेषवाचकाः अपि पितृशब्दवाच्याः भवन्ति इति निरुक्ते निघण्टौ च द्रष्टव्यं भवति। सम्यक् कथयति हविः प्रति पित्रादीनाम् ईश्वरत्वं स्वामित्वम्। हविस्तु यजमानस्य स्वं, हविः यद्वर्तते नाम समर्प्यमाणद्रव्यं, त्यज्यमानं द्रव्यं यद्वर्तते तत्र किं कथयति यजमानस्य स्वं, तच्च यजमानेन अज्ञाद्युद्देश्येन त्यक्तं, नाम अग्नौ स्थापनीयम् इति कृत्वा तत्र अग्नौ त्यक्तं चेत् आज्ञादिस्वामिकं भवितुमर्हति। अतः आज्ञादिस्वामिकं भवति। अतः कथयति अतः देवतात्वं त्यज्यमानद्रव्योद्देश्यत्वविशेषात्मकमेव इति भाष्यरीत्यापि पर्यवस्यति इत्यर्थः। नाम भाष्यरीत्या अपि पितृदेवत्यम् इति रूपमपि साधयितुं शक्यते इति कश्चन यत्नः व्याख्यात्रा कृतः दृश्यते। अत्र व्याख्यात्रा वा अथवा उद्ग्रन्थे कृतः अयं यत्नो वा तत्तु द्रष्टव्यम्। नाम युक्त्या कथञ्चित् पितृदेवत्यम् इत्यपि रूपं साधयितुं शक्यते इति काचित् अत्र भाष्यविप्रतिपत्तिं प्रकटय्य भाष्यस्य एव तत्र स्थलान्तरं प्रदर्श्य एवं रीत्या वा अत्र अर्थं गृहीत्वा पितृदेवत्यम् इति रूपं साधयितुं शक्यते इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रम् अस्ति पादार्घाभ्यां च इति। सूत्रे द्वे पदे स्तः पादार्घाभ्याम् इति एकं च इति चापरम्।
एवं खलु तत्र पादश्च अर्घश्च पादार्घौ इतरेतरयोगद्वन्द्वौ समासौ भवति। ताभ्यां पादार्घाभ्यां च इति तु अव्ययं भवति। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं वर्तते। व्याख्याता कथयति तादर्थ्ये यदिति शेषः, अर्थात् देवतान्तात् तादर्थे इत्यस्मात् सूत्रात् तादर्थे इत्यस्य अनुवर्तनं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र उपलभ्यन्ते। समीचीनं। कः अर्थः? व्याख्यात्रा तु उक्तं तादर्थ्ये यत् इति शेषः, अर्थात् चतुर्थ्यन्तात् अर्घ इति शब्दात् तादर्थ्ये इति शब्दात् च स्वार्थे क्षन्तव्यः पाद इति शब्दात् अर्घ इति शब्दात् च तादर्थ्यार्थे गम्यमाने स्वार्थे यत् प्रत्ययः भवति इति सूत्रस्य अर्थः। एवं खलु उदाह्रियते किम् अर्घ्यम् इति। अर्घार्थम् उदकम् इति विग्रहः। अर्घः पूजा, मूल्ये पूजा विधावर्घः इत्यमरः। अर्घो अर्थात् पूजा। समीचीनं। तर्हि अर्घशब्दात् यत् भवति, यति सति यस्य चित्तेन अलोपे सति अर्घ्य अर्घ्य सु अं पूर्वरूपम् अर्घ्यम् इति रूपं सिद्धं भवति। परन्तु ततः पूर्वं पाद्यम् इत्यपि रूपं वर्तते खलु, तद्विषयेपि कथनीयं खलु, तत्र विशेषः नास्ति, अतः नोक्तवान् स्यात्। पादार्थम् उदकं पाद्यं, पाद यत्, पाद या पाद्य, सु अं पूर्वरूपं पाद्यम् इति सिद्ध्यति। एवम् अर्घ्यम्। समीचीनम्। इति उदाहरणद्वयम् अत्र भवति। अग्रे वार्तिकम् अस्ति। नवस्य नु आदेशः, पुनः वदामि, नवस्य नु आदेशो तनप्खाश्च प्रत्यया वक्तव्याः। वार्तिकस्य पदच्छेदं पश्यामः, पदपरिचयं विग्रहं च पश्यामः। नवस्य षष्ठ्यन्तं वर्तते, नु इति लुप्तप्रथमाकं वक्तुं शक्यते। आदेशः प्रथमान्तं वर्तते। तनप्खः तनप्खाः इति प्रथमा बहुवचनान्तं वर्तते। अत्र विग्रहः कथं? तनप् च तनप् च खश्च। पुनः वदामि, तनप् च तनप् च खश्च। तनप्खाः इतरेतरयोगद्वन्द्वः। च इति अव्ययं, प्रत्ययाः इति प्रथमान्तं, वक्तव्याः इत्यपि प्रथमान्तं। व्याख्याता कथयति वार्तिकमिदं, नाम इदं वार्तिकं वर्तते। कथयति एते प्रत्ययाः अत्यन्तस्वार्थिकाः, नाम अत्यन्तस्वार्थे इमे प्रत्ययाः विधीयन्ते इति भावः। न तर्हि वार्तिकस्य अर्थः कः इति चेत्, नव इति शब्दः यः वर्तते, नव संख्यावाचकः नास्ति, सः तु नान्तः वर्तते, नवन् इति। न एषः नूतनाद्यर्थे भवति। नवशब्दात् स्वार्थे तनप् ख एते प्रत्ययाः भवन्ति। अपि च नव इत्यस्य स्थाने नु इति आदेशः अपि भवति इति वार्तिकस्य अर्थोऽत्र भवति। एतावान् विशेषः सद्यः एतद् वार्तिकस्य भवतु। उदाहरणानि अग्रे पठिष्यामः। अद्यतनपाठम् अत्रैव उपसंहरामः।
मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य दशमः पाठः अस्माकं क्रमे सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।